ॐ श्री हनुमते नमः। पंचमुख हनुमत कवचम्। अथ ध्यानम् कवच्यामि। शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमत् प्रियम्। पञ्चकप्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिरुक्कं सर्वकामार्थसिद्धिदम्। पूर्वतो वानरं वक्त्रं कोटिसूर्यसमं प्रभं दैष्ट्राकरालवदनं भ्रूकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुष्पं भीषणमभयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषप्रोतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारपक्ष्यमं महासुरम्। जघान शरणं तस्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। त्रिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणं भूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्भिस्वतो मुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटे रूपशोभिताङ्ग्रं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परं शत्रुं संहर मां रक्ष श्रीमन्नपदन्नवर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिप्स्यति लिप्स्यति वामतले
यदि नश्यति नश्यति सपतवं यदि मुच्यति मुच्यति वामलता शिवं कवचं पठित्वा तु महाकवचं पठेन्नररम् एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणम् पठे नित्यं पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शम्भ्रम् चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणम् पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन्नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यं दृष्टकामार्थसिद्धिदम् नववारं पठेन्नित्यं राजभोगमवाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् स्मरणेनैव ममाबलापनुयात् इति सुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तम् श्रीपञ्चमुखहनुमत्कवचम् श्रीपञ्चमुखी हनुमान कवच समाप्तम्।